भवतु। अद्यदिने अस्माकं वर्गे माता आगच्छति आशीर्वादं दत्वा। माता सर्वे आशीर्वाद ददति। भवान् कृते कोऽपि समस्या अस्ति तत् समस्यां निवारणं करोति। मम पादे कङ्कणानि चुभति, कङ्कणानि चुम्बति। माता तस्य पादे कङ्कणं चुम्बति। ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः।
¡Gracias!
पदे व्यवसाय सर्थं भ्रष्टाचारे धनं उच्च पदे व्यवसाय सर्थं